ओम ध्यानम् आकृष्टे नरजसा वर्तमानानि वेशयन्नमृतम् मर्त्यञ्च हिरण्ययेन सविदारथेन देवो यादिभुवनानि पश्यन् अन्यन्दोदम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतौ कद्रुत्राय प्रचेदसे मेदुष्टमायतव्यते नारायण परब्रह्मणे नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि ब्रह्मा देवानां पदवे कवीनां जलवे प्राणां महिषां मृगाणां श्येना गृध्रा नागस्वरे दर्पणा नागोधामः पवित्रमध्ये दरे अङ्गस परिवार कलशस्थापन देवताभ्यो नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि अज एकपादरगात् पुरस्तात् विश्वभूतानि प्रतिमोदमानः तस्य देवा प्रसवयन्ति सर्वे राष्ट्रपदासो अमृतस्य गोपाः विभ्राजमानः समिधान उग्रः आन्तरिक्षमरुहद गन्द्याम् ततो सूर्यम् देवमजमेकपादौ राष्ट्रपदासो अनयन्ति सर्वे पूर्वाभाद्रा नक्षत्र देवताभ्यो नमः अज एकपाद देवताभ्यो नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि वारदेवताभ्यो नमः ॐ बृहस्पते अधिय दर्य अर्हा द्विवद्विभाधिकृतमज्जनेषु यद्वेद यक्षवसर्त प्रजा तदस्मादुत्र विनन्दे ब्रह्म ज्ञानम् प्रथमम् पुरस्ताद्विषे मदः सुरजो वेन आवह सबुद्रिया उपमा अस्य विष्ठा सदस्य यो निमदश्च विमः इन्द्रम् वो विश्वदस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः देवताभ्यो नमः बृहस्पतये नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि परञ्जत्रेण मुक्कण्डेश्वर स्वामिने नमः चन्दनाभिषेक पूजाम् च करिष्ये नभस्तलान्न भुवन ब्रह्माण्ड वा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलि विलसत् पूर्णेन्दुमान्द्रामृतैः हस्तोकामृतलोकमीशमनिशौ रुद्राण वा काण्ड्यपन्याये दीप्सितसिद्धये द्रुपदम् विप्राभिषिञ्जेक्षिमा ब्रह्माण्ड व्याप्तदेहा भजहिमरुजा भाजमाना भुजङ्गैः कण्ठे कालाकमग्धा कलितशिकलाश्चण्डकोदण्डहस्ताः त्रयक्षा रुद्राक्षभूषा प्रणवहरा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसोक्त प्रकटित विभवा न प्रयच्छन्तु सौख्यम् भूमिर्भूम् नाद्योर्वरिणान्तरिक्षम् महित्वा ्यजिलेग्निमन्नादमन्नाद्यायाददे आयङ्गो कृष्णिरक्रमे तदनन् मातरम् पुनः पितरम् च प्रयन् स्वमविराजति वाक्पतङ्गाय श्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तः शरदि रोचना व्यख्यन्महिषः सुवः यद्वा क्रुद्धः परोपमन्युनायदवत्या सुकल्पमग्ने दत्तव पुनस्त्वोद्वेपयामसि यते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावधवश्च समाभरन् मेदिने देवे वसुन्धरा स्यात् वसुधा देवे वासवे ब्रह्मवर्चत पितृणा श्रोत्रम् चक्षुर्मणः देवे हिरण्यगर्भिणे देवे प्रसोवरे सलने सत्यायने सीता समुद्रपते सावित्रे आना देवे मह्यङ्गे महाधरणे महाद्यतिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे
रत्ने व्यापिने सरस जलिहा वायुमते जलजयने स्वयं धाराजा सत्यं तो परिमेदिने सोपरिदत्तंगाया विष्णुपत्ने महें देवे माधवे माधव प्रिया लक्ष्मी प्रिय सखे देवे नमाम्यच्युत वल्लभा धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपाम् पुण्यामस्य उपशृणामि वाचम् महे देवीं विष्णुपत्नीम जोग्याम् प्रतीचे मे नागो हविषाय जामः त्रेधा विष्णुरुरगाय विचक्रमे महेन्दिवं पृथिवीमन्तरिक्षौ तच्छ्रोणैतिश्रव इच्छमाना पुण्यग्श्लोकैर्यमानाय गृण्वते योना पृथिविपमानुक्षरा निवेशने यच्छा न शर्म जप्रधादेवा गन्धर्वा मनुष्या पितरोऽसुरास्ते जागो सर्वभूताना मेदिने महदा महीसा वित्री गायत्री जगज्जर्वे पृथ्वी बहुला विश्व भूता कथमाघाया सा सत्ये त्यमृते निवसिष्ठः इक्षुधार्यवशस्य फलाढ्यै पारिजातदशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तये सकललोकधरित्री श्यामाम् विचित्रान् नवरत्नभूषिताम् तुङ्गगयोधरान्विताम् इन्देवनाक्षीम् नवजालिमञ्जरीम् सुगन्धदान शरणम् भजामहे सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः शान्ताग्निना शान्ता सामे शान्ता जुजगो जमयत अन्तरिक्षको शान्तं तद्वाजुना शान्तं तन्मे शान्तं जुजगो जमयत ज्योश्यान्ता सा नित्येन शान्ता सा मे शान्ता जगो जुमयतो शान्तिरन्तरिक्षको शान्तिर्द्योश्शान्तिर्दिशश्शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिर्नित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गोशान्तिरजा मनःशान्तिश्शान्तिरेव शान्तिश्शान्तिर्मे अस्तु शान्तिः सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नादि भवे भव स्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूततमनाय नमो मनोन्मनाय नमः अघोरेभ्यो
गोरत गोरेभ्य गोर गोरतरेभ्य सर्वेभ्य सर्व सर्वेभ्य नमस्ते अस्तु रुद्ररूपेभ्य तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु न शिवो नास्ते यजमानोऽसौ आयुराजास्ते सुप्रजास्त्वमाजास्ते सजातवनश्यामाजास्ते उत्तरादेव यज्यामाशास्ते भूयाहविष्करणमाशास्ते दिव्यन्धामाशास्ते विश्वं प्रियमाशास्ते हविषाजास्ते तदस्यात्तदध्यात् तदस्मै देवारासन्ताम् तदग्निर्देवो देवेभ्यो वनदे वयमग्नेर्मानुषाः इष्टं च वेतं च उभेदनाद्या पृथिवेह गोहदस्वादाम् यः गतिर्वामस्येदम् च नमो देवेभ्यः पार्वतीपदये हर हर महादेव हर ईश्वर भगवान् की जय। సంపూర్ణంగా ఈ 25వ రోజు చందనాభిషేకం ఆ యొక్క ముక్కంటేశ్వర స్వామి వారి కరుణారా వీక్షించారు. సుగంధ ద్రవ్య భరితమైన చందనాన్ని మీ అందరికి కూడా పంపించి ఏర్పాటు చేస్తున్నారు.